है किसी हनुमान भक्त में दम जो आज जय बजरंग बली लिख के दिखाए, लिख दो, आपको जल्दी ही खुशखबरी मिलेगी। हनुमानञ्जना सूनुः वायुपुत्रो महाबलः रामेष्ठः सल्गुणः सकः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीतासन्देशहारकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् न भयं विद्यते तस्य सर्वत्र विजयी भवेत्। स्वस्ति श्री हनुमत् 12 नाम स्तोत्रं सम्पूर्णम्।